रिकार्डिंग जायमाने अस्ति महोदय। एवम् एवम् एतत् स्क्रीन् शेर् करोमि निमेषम्। दृश्यते वा? स्क्रीन् दृश्यते वा? दृश्यते। आं महोदय दृश्यते। अस्तु तर्हि ह्यः अस्माभिः प्रथमं सूत्रम् आरब्धमस्ति। समर्थः पदविधिः इति समासप्रकरणे सिद्धान्तकौमुद्यां समासप्रकरणे प्रथमं सूत्रमस्ति। अस्य संख्या अस्ति 647। अत्र समर्थः इति प्रथमान्तं पदं, पदविधिः इति प्रथमान्तं पदम्। अस्मिन् सूत्रे पदद्वयम् अस्ति। द्वे पदे स्तः। समर्थः इति एकं पदं, पदविधिः इति एकं पदम्। अत्र सूत्रस्य प्रकारः अस्ति परिभाषासूत्रम्। भवद्भिः सूत्रप्रकाराः ज्ञायन्ते वा? जानन्ति? 6 प्रकाराः सन्ति सूत्रस्य। षड्विधं सूत्रमुच्यते इति वदन्ति। कश्चित् जानाति वा? परिभाषासूत्रम् एवं नियम एवं सूत्रम् अधिकारसूत्रम् अतिदेशसूत्रम् एवं संज्ञासूत्रम् अवशिष्टम्। तत्र कारिका अपि अस्ति। संज्ञा च परिभाषा च विधिर्नियम एव च अतिदेशोऽधिकारश्च षड्विधं सूत्रमुच्यते इति। तत्र समर्थः पदविधिः इति परिभाषासूत्रम् अस्ति। सूत्रप्रकारान् न जानन्ति केचित् सन्ति वा तादृशाः? हरि ओम्। निस्सङ्कोचं वदन्तु भवन्तः। सन्देहः कोऽपि मास्तु। सूत्रप्रकारान् यदि न जानन्ति चेत् सूचयन्तु, अहं सर्वान् वदिष्यामि। श्रूयते खलु? हरि ओम्। आं श्रूयते महोदय, श्रूयते। अस्तु तर्हि आवश्यकं चेत् अहं ग्रुप् मध्ये प्रेषयामि। सम्प्रति परिभाषासूत्रम् इत्युक्ते किं तत् तावत् उक्त्वा अग्रे गच्छामि। समर्थः पदविधिः इति परिभाषासूत्रमस्ति। तर्हि अनियमे नियमकारिणी परिभाषा इति उच्यते। सूत्रार्थस्य अवगमने, सूत्रार्थस्य बोधने, कार्यकरणे वा नाम कथं प्रवर्तनीयं तत् यत् सूत्रं वदति तद् भवति परिभाषासूत्रम्। सूत्रार्थं सूत्रं विधिसूत्रं वदति। विधिसूत्रं किं वदति? एतत् करणीयं नाम इको यणचि, इकः स्थाने यण् अचि संहितायाम् इति उच्यते। इकः स्थाने यण् कुर्वन्तु इति विधिसूत्रेण उक्तम्। एतत् सन्धिसम्बद्धं सूत्रमस्ति, भवन्तः प्रायः जानन्ति। इकः स्थाने यण् कुर्वन्तु इति विधिसूत्रेण उक्तम्। किन्तु साक्षात् कथं करणीयं तत् परिभाषासूत्रं वदति। परिभाषा इत्युक्ते सूत्रस्य अवगमने कथं प्रवर्तनीयं, कार्यकरणे कथं प्रवर्तनीयम् इति यत् सूत्रं वदति तद्भवति परिभाषासूत्रं। समर्थः पदविधिः इति परिभाषासूत्रम् उच्यते। अधुना पश्यामः अस्य कः अर्थः। सामान्यतया अस्माभिः मुख्याः अंशाः प्रथमे अंशाः दृष्टाः। प्रथमान्तं पदमस्ति, अत्र पदद्वयमस्ति इत्यादयः। अधुना प्रत्येकं शब्दस्य अर्थः अस्माभिः अवगन्तव्यः। समर्थः इत्युक्ते किं, पदविधिः इत्युक्ते किम्। पदविधिः समर्थः भवति इति सामान्यः अर्थः। सिद्धान्तकौमुद्यां वृत्तौ किमुक्तमस्ति? पदसम्बन्धी यः विधिः सः समर्थाश्रितः बोध्यः। पदसम्बन्धी विधिः यः अस्ति, यत्र यत्र अस्ति, सः समर्थाश्रितः भवति इत्युक्ते किम्? तर्हि आदौ तावत् पदविधिः इत्युक्ते किम् इति ज्ञातव्यं। पदसम्बन्धी विधिः इत्युक्ते किम् इति ज्ञातव्यम्। तत्र वर्णसम्बन्धी विधिः एकः भवति, पदसम्बन्धी विधिः एकः भवति। वर्णसम्बन्धी इत्युक्ते किं? मया किञ्चित् ह्यः उक्तं। यथा
पुस्तकं कृष्णस्य आलयः रामस्य इति किञ्चित् कस्मिंश्चित् वाक्ये किञ्चित् अस्ति एवं क्रमेण तत्र पुस्तकं कृष्णेन सम्बद्धमस्ति आलयः रामेण सम्बद्धः अस्ति कृष्णशब्दस्य आलयशब्देन परस्परान्वयः नास्ति सम्बन्धः नास्ति किन्तु कृष्णस्य इत्यत्र विद्यमानः अकारः अन्ते विद्यमानः अकारः आलयः इत्यत्र विद्यमानः प्रथमं विद्यमानः आकारः इत्यनयोः संहिता अस्ति अतः अत्र सन्धिः भवति कृष्णस्य इत्यत्र अन्ते विद्यमानः अकारः अ इति वर्णः आलयः इत्यत्र विद्यमानः आ इति वर्णः अत्र वर्णविधिः भवति तत्र परस्परान्वयस्य आवश्यकता नास्ति अतः कृष्णस्य आलयः इत्यत्र वर्णविधिः भवति नाम सन्धिः भवति किन्तु पदविधिः न भवति पदविधिः इत्युक्ते किं तर्हि पदम् उद्दिश्य अथवा पदानि उद्दिश्य विधीयमानः अथवा क्रियमाणः कश्चन विधिः नाम पदविधिः वर्णान् उद्दिश्य यत् क्रियते तद्भवति वर्णविधिः पदानि उद्दिश्य यत् क्रियते तद्भवति पदविधिः किञ्चित् भेदः स्पष्टः आं महोदय हा आम् हा तर्हि पदविधिः इत्युक्ते पदानि उद्दिश्य क्रियमाणः विधिः पदविधिः पदविधिः इत्यत्र पञ्चवृत्तयः अन्तर्भवन्ति पञ्च केचन प्रकाराः अन्तर्भवन्ति तत्र समासः कृदन्तं तद्धितान्तं सनाद्यन्तधातवः तथा एकशेषः इत्येते पञ्च प्रकाराः अन्तर्भवन्ति अधुना सर्वेषां विषये विस्मरन्तु समासः एकः पदविधिः अस्ति इत्येतत् तावत् स्मरणे स्थापयन्तु तावदेव आवश्यकं तत्र पदविधिः इत्यत्र पञ्च अंशाः अन्तर्भवन्ति तेषु एकः अस्ति समासः समासः पदविधिः अस्ति इति अस्माभिः ज्ञातव्यं सन्धिः वर्णविधिः अस्ति समासः पदविधिः अस्ति किमर्थं पदानि उद्दिश्य एव कार्यं भवति समासे पदानि उद्दिश्य कार्यं भवति अतः समासः पदविधिः भवति इत्येवं प्रकारेण अस्माभिः पदविधिः इत्यस्य अर्थः सामान्यतया अवगतः अनन्तरं समर्थः सामान्यतया समर्थः इत्युक्ते भाषायां वयं शक्तिमान् यः अस्ति यस्य सामर्थ्यम् अस्ति अथवा यस्य शक्तिः अस्ति सः समर्थः इति वदामः अत्र सामर्थ्यम् इत्युक्ते किं समर्थः इत्युक्ते किम् अत्रापि काचित् शक्तिः अस्ति एव सामर्थ्यम् अस्ति एव किन्तु शास्त्रदृष्ट्या व्याकरणदृष्ट्या कथम् अस्य अर्थः करणीयः तत् पश्यामः अत्र सामर्थ्यं व्याकरणशास्त्रे द्विप्रकारकं भवति व्यपेक्षाभावसामर्थ्यम् एकार्थीभावसामर्थ्यम् एतस्य तावती आवश्यकता नास्ति किन्तु केवलं भवतां ज्ञानाय सामान्यतया वदामि अहम् एकार्थीभावसामर्थ्यं तथा व्यपेक्षाभावसामर्थ्यम् इति द्विप्रकारकं सामर्थ्यं भवति व्यपेक्षाभावसामर्थ्यं यदस्ति तद् वाक्ये भवति कथं रामः सीतया सह वनं गच्छति इत्यादि वाक्यानि सन्ति तत्र प्रत्येकं पदं स्वस्य अर्थम् अपि बोधयति पुनः वाक्यस्यापि अर्थं बोधयति प्रत्येकं पदं परस्परम् अन्वितं भवति परस्परसहकारेण समग्रस्य वाक्यस्यापि अर्थं बोधयति अत्र भवति व्यपेक्षाभावसामर्थ्यं नाम वाक्ये विद्यमानानि पदानि परस्परं सम्बद्धानि अपि भवन्ति स्वस्य अर्थम् अपि बोधयन्ति व्यपेक्षाभावसामर्थ्यं यदस्ति तत् वाक्ये एव भवति अन्यदस्ति एकार्थीभावसामर्थ्यम् एकार्थीभावसामर्थ्यम् अस्माभिः पदेन एव अर्थः ज्ञायते यत्र एकः अर्थः बोधितः भवति यथा सीतायाः पतिः सीतापतिः इति समस्तपदं तेन कश्चन एकः अर्थः बोधितः रामसीतालक्ष्मणाः इति किञ्चित् समस्तपदमस्ति
तत्र समूहरूपः एकः अर्थः बोधितः। पीताम्बरः, पीतम् अम्बरं यस्य सः सः कः? पीताम्बरः। तर्हि पीताम्बरः कृष्णः इति कश्चन एकः अर्थः एतैः पदैः बोधितः। नाम समासे किं भवति? एकार्थीभावसामर्थ्यं भवति। स्पष्टं जायते? समर्थः इति यत् पदं सूत्रे अस्ति तत्र सामर्थ्यम् इत्युक्ते किम् इति अस्माभिः ज्ञातव्यम्। एतत् सामर्थ्यं द्विप्रकारकं भवति। व्यपेक्षाभावसामर्थ्यम्, एकार्थीभावसामर्थ्यं। व्यपेक्षाभावसामर्थ्यं वाक्ये भवति, एकार्थीभावसामर्थ्यं वस्तुतः वृत्तिषु भवति, समासे भवति इति सम्प्रति जानन्तु। स्पष्टमस्ति वा? आं महोदय। आम् तर्हि समग्रः अर्थः कः? पदसम्बन्धी यः विधिः सः समर्थाश्रितः भवति। पदसम्बन्धी विधिः यत्र यत्र अस्ति, उदाहरणार्थं समासः, सः विधिः समर्थाश्रितः भवति। सामर्थ्यम् एव आश्रीयते इति अर्थः। समर्थाश्रितः भवति। तत्र उदाहरणम् एवम् एतदेव उदाहरणं स्वीकुर्वन्तु। पुस्तकं कृष्णस्य, आलयः रामस्य। अत्र सामर्थ्यं केषु पदेषु अस्ति? परस्परं सामर्थ्यं। तर्हि पुस्तकम् इत्यस्य कृष्णस्य इत्यनेन पदेन अस्ति। आलयः इत्यस्य रामेण नाम रामः इति पदेन अस्ति, रामस्य इति पदेन अस्ति। अतः अत्र समासः यदि करणीयः तर्हि पुस्तकं तथा कृष्णस्य इत्यनयोः मध्ये एव समासः भवति, तथा आलयः रामस्य इत्यनयोः मध्ये एव समासः भवति। कृष्णस्य तथा आलयः इत्यनयोः समासः न भवति। नाम येषां पदानां वयं समासं कर्तुम् इच्छामः तेषां परस्परं सामर्थ्यम् अपेक्षते, सम्बन्धः अपेक्षते इत्येतदेव समर्थः पदविधिः इति सूत्रं वदति। वस्तुतः समर्थः पदविधिः इति सूत्रं केवलं समासस्य कृते नास्ति, एतत् स्मरणे स्थापयन्तु। तर्हि कृदन्तं, तद्धितान्तम्, एकशेषः, सनाद्यन्तधातवः, धातुवृत्तयः, एतेषां सर्वेषां कृते समर्थः पदविधिः इति सूत्रमस्ति। अस्माभिः केवलं अस्मिन् सन्दर्भे, समासस्य सन्दर्भे एव सम्प्रति अस्य अर्थः करणीयः अस्ति। समर्थः पदविधिः इत्युक्ते पदविधिः समर्थाश्रितः भवति। यत्र पदेषु सामर्थ्यमस्ति तत्रैव समासस्य सन्दर्भे समासः भवति इति अर्थः। स्पष्टं जायते वा? स्पष्टं महोदय। येषां केषामपि पदानां समासः न भवति इति अर्थः। यत्किञ्चित् पदं कस्माच्चित् परिच्छेदात् कस्माच्चित् वाक्यात् स्वीकृतं, अन्यदेकं पदं कस्माच्चित् स्वीकृतम्, उभयोः समासः कृतः इति कदापि न भवति। तत्र परस्परं सामर्थ्यम् अवश्यम् अपेक्षते इति अस्य निष्कर्षः भवति। अग्रे गच्छामः। अग्रिमं सूत्रं पश्यन्तु। महोदय, भवत्याः टिप्पण्याम् अस्ति एकं वाक्यं, सामर्थ्यं नाम अभिव्यक्तियोग्यता इति। तत्र तत्र अभिव्यक्तियोग्यता इत्युक्ते वयं यत् अभिव्यञ्जयितुम् इच्छामः, यद् वयं प्रतिपादयितुम् इच्छामः, अस्तु, तत् योग्यता इति अर्थः। अस्तु, धन्यवादः। अनन्तरं विधि इति पुल्लिङ्गपदं वा अत्र वृत्तौ सः इत्येव विशेषणं विधिः दत्तम्? इति आम् पुल्लिङ्गशब्दः अस्ति। सः विधिः, ते विधयः एव। अनन्तरं प्राक् कडारात् समासः इति सूत्रम्। एतत् समासस्य अधिकारसूत्रमस्ति। पूर्वम् अस्माभिः दृष्टं समर्थः पदविधिः इति परिभाषासूत्रं वर्तते। प्राक् कडारात् समासः इति अधिकारसूत्रं वर्तते। अधुना अधिकारः इत्युक्ते किम्? अधिकारसूत्राणि यानि सन्ति तानि स्वस्य स्थाने किमपि न बोधयन्ति, किमपि न ज्ञापयन्ति। नाम स्वस्य स्थाने तेषां किमपि प्रयोजनं नास्ति। प्राक् कडारात् समासः इत्येतस्मिन् स्थाने एव अस्य सूत्रस्य किमपि प्रयोजनं नास्ति। तर्हि एतस्मात् सूत्रात् आरभ्य अग्रिमाणि यानि सूत्राणि सन्ति तत्र प्राक् कडारात् समासः इत्यस्य कार्यं वर्तते अथवा अधिकारः वर्तते। अतः एतत् अधिकारसूत्रं भवति।
अस्तु, अत्र कति पदानि सन्ति? प्राक् कडारात् समासः त्रीणि त्रीणि पदानि सन्ति। प्राक् इति अव्ययं, कडारात् इति एकं पदं, कडारात्। समासः इति एकं पदं, त्रिपदात्मकं सूत्रमस्ति। कडारात् इति पञ्चमी विभक्तिः अस्ति, समासः इति प्रथमा विभक्तिः अस्ति, प्राक् इति तु अव्ययं वयं जानीमः। अधुना अस्य वृत्तिः वर्तते कडाराः कर्मधारये इत्यतः प्राक् समासः इत्यधिक्रियते। अनेन सूत्रेण समासस्य अधिकारः उक्तः अस्ति। नाम समास इतः परम् अष्टाध्याय्याम् एतस्य संख्या अस्ति द्वितीयाध्यायस्य प्रथमपादस्य तृतीयं सूत्रम्। इत्येतस्मात् सूत्रादारभ्य अग्रे द्वितीयाध्यायस्य द्वितीयपादस्य प्रायः 38 सूत्रम्। अष्टाध्याय्यां संख्यां वदामि अहं। 213 इति प्राक् कडारात् समासः इत्यस्य संख्या। 238 इति सूत्रं पश्यन्तु भवन्तः अष्टाध्याय्यां। तत्र सूत्रमस्ति कडाराः कर्मधारये। अत्र तु कौमुदी संख्या दत्ता अस्ति, किन्तु अष्टाध्याय्यां संख्या अस्ति 238 इति। कडाराः कर्मधारये इत्येतत् सूत्रपर्यन्तं, कडाराः कर्मधारये इति यत् सूत्रमस्ति तत् सूत्रपर्यन्तं समासः इत्यस्य अधिकारः अस्ति इति सूत्रस्य अर्थः। अवगम्यते? कडाराः कर्मधारये इति यत् सूत्रमस्ति तावत्पर्यन्तं समासः इत्यस्य अधिकारः। अधुना समासः इत्यस्य अधिकारः इत्युक्ते किं? तर्हि तावत्पर्यन्तं यानि यानि कार्याणि उक्तानि सन्ति तानि समासविषयकाणि कार्याणि अथवा तानि समासम् उद्दिश्य उक्तानि कार्याणि सन्ति। तेषु तैः सर्वैः अपि सूत्रैः समासः उक्तः अस्ति, समाससम्बद्धकार्याणि उक्तानि सन्ति। नाम इतः अग्रे कडारः कर्मधारये इत्येतत् पर्यन्तं, वस्तुतः तस्मात् प्राक् पर्यन्तं नाम पूर्वं सूत्रं यदस्ति तावत्पर्यन्तं समासः इत्यस्य अधिकारः अस्माभिः ज्ञातव्यः। तावत्पर्यन्तं समासः भवति। समासविधायकानि सूत्राणि सन्ति, समासविषयकानि कार्याणि उच्यन्ते इति अस्य सूत्रस्य अर्थः। एतादृशं सूत्रमुच्यते अधिकारसूत्रम् इति। स्पष्टं जायते? हरि ओं जी, आम् अहं महोदय। राममूर्ति। हाँ, महोदय। ह्यः भवती उक्तवती समास प्रकरणम् अष्टाध्याये द्वितीय अध्याये चतुर्थपादे आगच्छति इति उक्तवती, परन्तु अद्य अधिकारः नास्ति, प्रथमे द्वितीये द्वितीयाध्याये प्रथमे पादे द्वितीयपादे अस्ति। अन्यानि समाससम्बद्धाः ये विषयाः सन्ति ते अन्यान्य अध्यायेषु सन्ति। षष्ठे अध्याये अपि सन्ति, द्वितीयाध्यायस्य चतुर्थे पादे अपि सन्ति। तानि समाससम्बद्धानि सूत्राणि तानि अन्यत्रापि कुत्रचित् प्रयुक्तानि भवन्ति, किन्तु समासविधायकानि सूत्राणि नाम अस्य शब्दस्य अनेन समासः भवति, अयं समासः भवति, एवं प्रकारकाणि सूत्राणि समासस्य अधिकारे भवन्ति। तत्र भेदः अस्ति। अवगम्यते? अस्तु अस्तु। यथा अस्माभिः कारके अपि दृष्टं, कारकस्य अधिकारः, तत्र मध्ये कर्मप्रवचनीयसंज्ञा उक्ता अस्ति। तर्हि तद्वत् सूत्राणि द्वितीयाध्यायस्य प्रथमे तथा द्वितीये पादे सन्ति। अन्यत्रापि तेषां संख्या तु अल्पा अस्ति, किन्तु आहत्य सिद्धान्तकौमुद्यां पश्यामः चेत् 350 इति संख्या प्रायः भवति। तर्हि एतावन्ति सूत्राणि कथम् आगतानि इति चेत् तत्र समासप्रकरणसम्बद्धानि सन्ति, तानि समासस्य अधिकारेण सन्ति। तत् अहं ज्ञापयामि कथं भवति इति अनन्तरम्। अस्तु अस्तु। स्पष्टं जायते वा? अस्तु जि, गच्छामः। तदनन्तरम् अग्रे अस्ति सः सुपा इति सूत्रं पश्यामः। वक्तुं शक्यते अत्र कति पदानि अथवा विभक्तिः का इत्यादि? महोदय, द्वे पदे स्तः अत्र। तृतीया अस्ति, सः तु अव्ययम् अस्ति। सः इति अव्ययं भवति, सुपा इति तृतीया भवति। तत्र सुप् इति प्रातिपदिकं भवति। सुप्, सुपौ, सुपः, पकारान्तः शब्दः अस्ति, हलन्तः शब्दः अस्ति।
सुप् सुपौ सुपः प्रथमा, सुपं सुपौ सुपः द्वितीया, सुपा इति तृतीया अस्ति। अधुना सुप् इत्युक्ते किं? सुबन्तम् इति अर्थः ग्राह्यः। सः सुपा इति सः सुपा एतत् समासस्य अधिकारे आयाति। अधुना पश्यन्तु, प्राक्कडारात् समासः इत्यस्य संख्या अस्ति 2 1 3 इति, सः सुपा इत्यस्य संख्या अस्ति 2 1 4। नाम समासस्य अधिकारः अधुना आरब्धः अस्ति। अतः सामान्यतया अर्थं वयं नाम वृत्तिम् अदृष्ट्वा अर्थं कथं कर्तुं शक्नुमः? तर्हि सः सुपा समासः, तत्र वृत्तिषु समासः इत्यस्य स्थाने किञ्चित् किं धातुरूपं विपरिणतम् अस्ति, यथा समस्यते इति क्रियापदम् अपि स्वीक्रियते। सः सुपा समासः भवति अथवा सः सुपा समस्यते इत्येवं प्रकारेण अत्र समासस्य अधिकारः। तत्र अनुवृत्तिः तथा अधिकारः इत्यनयोः भेदः अपि अस्ति। अधिकारः इत्यस्य क्षेत्रं व्यापकं भवति, दीर्घं भवति। अनुवृत्तिः किं भवति? केषुचित् सूत्रेषु एव भवति। केषुचित् सूत्रेषु केचन पूर्वसूत्रात् केचन शब्दाः, कानिचन पदानि अनुवर्तन्ते, तत्र अनुवृत्तिः भवति। किन्तु अधिकारः यः भवति, अधिकारः इत्यस्य क्षेत्रं व्यापकमस्ति। निमेषमेकम्, हे बन्द कर चिनु। अधिकारः इत्यस्य क्षेत्रं व्यापकं भवति, अनुवृत्तिः तु केषुचित् सूत्रेषु भवति, अनुवर्तते इति। अधुना प्राक्कडारात् समासः इत्यनेन उक्तम्, इतः आरभ्य समासस्य अधिकारः। सः सुपा इति अग्रिमं सूत्रमस्ति अष्टाध्याय्याः क्रमेण, तत्र समासस्य अधिकारः अस्ति। नाम सः सुपा समासः भवति अथवा सः सुपा समस्यते इत्येवं प्रकारेण वयम् अर्थं कर्तुं पारयामः। कः समस्यते इति कथं ज्ञातुं शक्यते? सुपा सः सुपा एव, सुप् एव समस्यते खलु? तदेव वृत्तौ अस्य योगविभागः कृतः अस्ति। सः सुपा किमिति? सः इति योगः विभज्यते, तदर्थमेव आदौ वाक्यम् आयाति सः इति योगः विभज्यते। अस्माभिः पूर्वं योगविभागः इति किञ्चित् दृष्टमासीत्। योगविभागः नाम सूत्रस्य विभागः क्रियते। यद् एकं सूत्रमस्ति तस्य विभागः क्रियते। किमर्थं क्रियते? इष्टसिद्ध्यर्थं क्रियते। इष्टं रूपं साधनीयमस्ति अथवा भाषायां प्रचलितानि पदानि रूपाणि वा साधनीयानि सन्ति, तदर्थं योगविभागः, सूत्रस्य योगविभागः क्रियते। यथा अस्माभिः एनपा द्वितीया इत्यादीनि सूत्राणि दृष्टानि आसन्, तथा सः सुपा इत्यत्रापि योगविभागः भवति। किमर्थं भवति, कथं भवति पश्यामः। सः इति योगः विभज्यते, नाम एतद् यद् एकं सूत्रमस्ति तस्य द्वयम्, एकः विभागः सः, अन्यः विभागः सुपा। अवगम्यते? प्रथमः विभागः सः, नाम सः इति एकं सूत्रम् इति अवगच्छन्तु, सुपा इति अन्यत् सूत्रम् इति अवगच्छन्तु। कथं? सः इति पक्षे किं भवति? तर्हि सः अधिकारात् अस्माभिः समस्यते इति प्राप्यते। सुबन्तं किं समस्यते चेत् सुबन्तम्। एतत् सुप्, सुबन्तं नाम सुप्, सुपा सः समस्यते इति अस्ति। तत् सुप् इति कथं प्राप्तं? तर्हि एतस्मात् पूर्वं सुबामन्त्रिते पराङ्वत्स्वरे इति सूत्रमस्ति, तत् वेदविषयकं, तस्य संख्या प्रायः 212 इति अस्ति इति मन्ये। तत् संख्याम् अनन्तरं वदिष्यामि। एतस्मात् पूर्वं सुबामन्त्रिते पराङ्वत्स्वरे इति किञ्चित् सूत्रमस्ति, तस्मात् सूत्रात् सुप् इति सः सुपा इत्यत्र अनुवर्तते। सुप् इत्युक्ते किं? सुबन्तं। तर्हि अर्थः कथं प्राप्तः अस्माभिः? सुबन्तं समर्थेन सः समस्यते। अधुना समर्थेन केन इति किमपि नोक्तं। समर्थेन इति कथम् आगतं? समर्थः पदविधिः इत्येतस्मात् समर्थेन इति अनुवृत्तं। तर्हि तत् विभक्ति विपरिणामेन अनुवृत्तमस्ति। सुबन्तं समर्थेन सः समस्यते। सः इति एकः योगविभागः कृतः, तत्र सः इति पदम् अस्ति एव। अनन्तरं सुप् इति सुबामन्त्रिते इत्येतस्मात् सूत्रात् स्वीकृतं। सुप् इत्युक्ते एव सुबन्तं। समर्थेन नाम अत्र समर्थस्य समर्थः पदविधिः इत्येतस्मिन् परिभाषया, इत्येतया परिभाषया अत्र समर्थः इति अनुवर्तते।
तदनन्तरं समासः इत्येतस्मात् समस्यते इति अनुवर्तते। समासः इत्यपि स्वीकर्तुं शक्यते अस्माभिः, अथवा समस्यते इत्यपि स्वीकर्तुं शक्यते। तत्र बहुत्र वृत्तिषु समस्यते इति पदमेव समासार्थं द्योतयितुं, समासं द्योतयितुं स्वीकृतमस्ति, क्रियापदमेव स्वीकृतमस्ति। तेन अन्वयः समीचीनः भवति, यतः समस्यते इति स्वीकृतमस्ति, नाम समासस्य अधिकारः अत्र अस्ति इति अर्थः। एवं प्रकारेण सः इति पक्षे सुबन्तं समर्थेन सह समस्यते इति अर्थः प्राप्तः, एकः अर्थः प्राप्तः। तत् समर्थं किं चेत् किं तिङन्तम् अपि समर्थं भवति इति अस्माभिः अवगन्तव्यम्। तिङन्तम् अपि समर्थं भवति। एतत् किमर्थम् एषः योगविभागः कृतः इति चेत् सुबन्तं सुबन्तेन सह तु समस्यते एव, तत्र नास्ति काचित् विप्रतिपत्तिः। सुबन्तं सुबन्तेन सह समस्यते एव, किन्तु तिङन्तम् अपि समस्यते, तत् ज्ञापयितुं तस्य तु उदाहरणानि अधिकानि न सन्ति। वेदेषु एव प्रयोगः अस्ति, लौकिके भाषायां तिङन्तेन समासस्य प्रयोगः नास्ति, वेदेषु एव तेषां प्रयोगः अस्ति। तत्रापि अधिकानि उदाहरणानि अथवा प्रयोगाः अधिकाः न सन्ति। तर्हि पाणिनीयं व्याकरणं कीदृशं व्याकरणमस्ति? लौकिकमपि अस्ति, वैदिकमपि अस्ति। तत्र व्याकरणानामपि यः विभागः क्रियते, तत्र कानिचन व्याकरणानि केवलं लौकिकव्याकरणानि, कानिचन केवलं वैदिकव्याकरणानि, किन्तु पाणिनीयं व्याकरणं यदस्ति तत् सर्वसमावेशकमस्ति। लौकिकम् अपि अस्ति, वैदिकम् अपि अस्ति। पुनः अन्यः कः विशेषः? एकमपि पदं किञ्चित् अस्माभिः श्रूयते, यत् नाम सूत्राणि सन्ति, तैः सूत्रैः बहूनां निर्वचनं क्रियते, बहूनां पदानां, बहूनां शब्दानां। केचन शब्दाः, कानिचन पदानि सन्ति, यानि पदानि एतेषु सूत्रेषु सूत्रनियमेषु नान्तर्भवन्ति, किन्तु तेषां कृते अपि पृथक् सूत्राणि, एकं वा भवतु, एकः एव प्रयोगः वा साधनीयः भवतु, तदर्थमपि पाणिनिना सूत्राणि प्रणीतानि सन्ति। तर्हि तादृशाणां प्रयोगाणां समर्थनार्थं विभिन्नानि सूत्राणि अपि सन्ति, कुत्रचित् योगविभागः अपि करणीयः भवति। तर्हि छन्दसि पर्यभूषयत्, अनुव्यचलत् इत्यादयः समासाः लभ्यन्ते। क्रियापदत्वं तु एतेषाम् अस्ति एव, किन्तु एतेषां समासत्वम् अपि अस्ति। पर्यभूषयत्, अनुव्यचलत् इत्येतादृशानि कानिचन पदानि समाससंज्ञाम् अपि लभन्ते। तत्र तेषां प्रयोजनम् अन्यदस्ति। वेदे एतेषां प्रयोजनम् अस्ति। किमर्थमत्र समासः इति भवन्तः पृच्छन्ति चेत् तस्य समाधानम् अहं वक्तुं न शक्नोमि। ये वैदिकाः भवन्ति ते तत्र नाम तत्र किं वदामः, स्वरप्रक्रियार्थं तत्र समासः कृतः अस्ति। पर्यभूषयत्, अनुव्यचलत् इत्यादीनि यानि उदाहरणानि लभ्यन्ते, एतेषां क्रियापदत्वं तु अस्ति एव, किन्तु समासत्वमपि अस्ति। तत्र वेदेषु किञ्चित् प्रयोजनं भवति तेषां। तर्हि एतादृशाणां प्रयोगाणां समर्थनार्थम् अत्र सः सुपा इत्यस्य सूत्रस्य योगविभागः करणीयः भवति। स्पष्टं जायते किञ्चित्? आं महोदय। हा, तर्हि अत्र कथं विभागः कृतः? प्रथमं तु सः इति विभागः कृतः। यदि अनुवृत्तिः स्वीकुर्मः चेत् सुपासः सुपा इति भवति, न स्वीकुर्मः चेत् सुपासः तिङन्तमपि भवति। एवं सुपासः सुप् इति। सुप् इत्यस्य अनुवृत्तिः स्वीकरणीया भवत्येव। आम् सः इत्यस्मिन् पक्षे अपि सुप् इत्यस्य अनुवृत्तिः अस्ति, सुपा इत्यस्मिन् पक्षे अपि सुप् इत्यस्य अनुवृत्तिः अस्ति एव। कथं? सः इत्यत्र सुप् समर्थेन समस्ते। तदर्थं किं? यत् किञ्चित् भवितुमर्हति, तत्र तिङन्तम् इति वृत्तिकारैः स्वीकृतमस्ति। तर्हि सुबन्तं समर्थेन अत्र किं ब्रैकेट् मध्ये अस्माकं कृते तिङन्तेन सह समस्यते इति एकः अर्थः भवति। सुबन्तं यदस्ति तत् तिङन्तेन सह समस्यते इति एकः जातः। अन्यः अर्थः तत्र भवति सुबन्तं सुबन्तेन सह समस्यते। सुपा इति पक्षे सुप् सुपा, पुनः सः अपि अत्र स्वीकरणीयं भवति, सः समस्यते।
सुप् सुपा सह समस्यते इति तिङन्तेन द्वितीयः इति अध्याहरणं वा अर्थः। तिङन्तेन इति अध्याहरणं वा तिङन्तेन इति किं जातं पृच्छतु। हा, हरि ओम्। तिना इति अध्याहरणं वा अत्र नवगतं महोदय, किम् अध्याहार्तव्यं? न न न तिङन्तेन इति अध्याहर्तव्यं वा तत्र सूत्रे नास्ति खलु एवम् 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 अध्याहारः करणीयः। एतत् स्क्रीन् दृश्यते वा? इतः गतं प्रायः निमेषः। किमर्थमिति समर्थेन इत्यपि सूत्रे तु समर्थः इत्येव अस्ति समर्थेन इत्यपि अध्याहरणं कर्तव्यम्। अध्याहारः इत्युक्ते समर्थः पदविधिः इत्येतस्मात् तत् विभक्तिविपरिणामेन अनुवृत्तं भवति। बहुषु अग्रे सर्वेषु सूत्रेषु भवति। सामर्थ्यमस्ति चेदेव समासः पदविधिः भवति। महोदय प्रश्नः क्षम्यतां योगविभागः इत्युक्ते किम्? सूत्रविभागः। योगः इत्युक्ते सूत्रस्य समानार्थकः शब्दः शास्त्रकारैः स्वीकृतः। अस्तु, धन्यवादः। अस्मिन् नाम व्याकरणशास्त्रे शास्त्रे योगविभागः, अन्येषु अपि शास्त्रेषु योगः इत्युक्ते सूत्रम् इति अर्थः ग्राह्यः। धन्यवादः। एवं प्रकारेण द्विधा अर्थः प्राप्तः। सः इत्येतस्मिन् पक्षे सुप् समर्थेन सह समस्यते, सुपा इति पक्षे सुप् सुपा सह समस्यते इति अस्माभिः प्राप्तम्। एतावत् अवगतं वा? हरि ओम्। आं महोदय। अधुना अत्र किं किम् उक्तमस्ति वृत्तिषु पश्यामः। एतत् मया अद्य यत् नोट्स् दत्तं तत्रापि संक्षेपेण दत्तमस्ति, अधिकः विस्तरः नास्ति तत्र। योगविभागस्य इष्टसिद्ध्यर्थत्वात् कतिपय तिङन्तोत्तरपदः अयं समासः। नाम अत्र किम् उक्तमस्ति? योगविभागस्य इष्टसिद्ध्यर्थत्वात् नाम इष्टसिद्ध्यर्थम् अस्माभिः योगविभागः कृतः। तस्मात् तिङन्तोत्तरपदः, यत्र तिङन्तम् उत्तरपदं भवति, पूर्वपदम् उत्तरपदम् इति भवन्तः जानन्ति। समासे सीतापतिः इत्यत्र सीता इति पूर्वपदं, पतिः इति उत्तरपदमस्ति। तर्हि तिङन्तोत्तरपदः समासः भवति, सः अपि अस्माभिः साधितः भवति। कथं साधितः? तर्हि एतदेव सूत्रं प्रमाणं। सः सुपा इत्येव सूत्रं तत्र प्रमाणं। पर्यभूषयत्, अनुव्यचलत् इत्यादीनि उदाहरणानि यानि वेदेषु लभ्यन्ते तेषां समर्थनं केन सूत्रेण क्रियते, तेषां प्रमाणं किं? तर्हि सः सुपा इत्येव। स च छन्दसि एव। छन्दसि इत्युक्ते वेदे। छन्दः इत्युक्ते अत्र पाणिनिना यत्र यत्र छन्दस् इति शब्दः प्रयुक्तः अस्ति तत्र सर्वत्र अर्थः वेदः इत्येव, वेदाः इत्येव। सुपा अन्यत् अत्र सुबन्तं समर्थेन सह समस्यते, वृत्तौ पश्य इति एकः विभागः। अनन्तरम् अनुव्यचलत् इत्येतदनन्तरं वाक्यमायाति सुपा सुप् सुपासः समस्यते। अत्र किञ्चित् दोषः अस्ति। सुप् सुपासः समस्यते तावदेव आवश्यकम्। समासत्वात् प्रातिपदिकत्वं। समासत्वात् प्रातिपदिकत्वम् इत्युक्ते किं? तर्हि समासस्य प्रातिपदिकत्वं भवति। केन सूत्रेण वक्तुं शक्यते? कृत्तद्धितसमासश्च। एवम् एवं प्रातिपदिकसंज्ञाविधायकानि सूत्राणि कति सन्ति? 3। कानि? कृत्तद्धितसमासश्च अर्थवतधातुप्रत्ययः प्रातिपदिकं, कृत्तद्धितसमासश्च सूत्रद्वयमेव। द्वयमेव। आम्। हरि ओम्। तर्हि एतद् भवन्तः पठितवन्तः स्युः। प्रातिपदिकम् इत्युक्ते किं? प्रातिपदिकसंज्ञाविधायकसूत्रद्वयमस्ति। अर्थवदधातुरप्रत्ययः प्रातिपदिकम् इति एकं सूत्रम्, अनन्तरं कृत्तद्धितसमासाश्च इति एकं सूत्रम्। एतत् सूत्रद्वयं प्रातिपदिकसंज्ञां वदति। अत्र किमर्थम् आगतम् इत्युक्ते समासस्यापि प्रातिपदिकसंज्ञा भवति इति अत्र निर्दिष्टम्। एतस्य प्रमाणमस्ति कृत्तद्धितसमासाः। नाम अर्थवत् अधातुः